ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಶ್ರಾವಣ ಮಾಸದ ಮೂರನೇ ಬುಧವಾರ ನಾವು ಸರ್ವಸಿದ್ಧಿಕರ ಗಣೇಶ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಮಂತ್ರದ ಹೆಸರೇ ಹೇಳುವ ಹಾಗೆ ಈ ಮಂತ್ರ ತುಂಬಾ ಬೇಗ ಸರ್ವ ಕಾರ್ಯ ಸಿದ್ಧಿ ಮಾಡ್ತದೆ ಮತ್ತು ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿ ಕೂಡ ಮಾಡ್ತದೆ. ಜೊತೆಗೆ ಈ ಮಂತ್ರ ವಿಘ್ನನಾಶ ಮಾಡ್ತದೆ, ಮನಸ್ಸಿಗೆ ನೆಮ್ಮದಿಯನ್ನು ಕೊಡ್ತದೆ ಹಾಗೂ ಸುಖ ಜೀವನವನ್ನು ಕರುಣಿಸ್ತದೆ. ಶ್ರಾವಣ ಬುಧವಾರದ ಈ ದಿನ ಈ ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಗಣೇಶ ದೇವರ ಪವಾಡದ ಒಂದು ಸತ್ಯಕಥೆಯನ್ನು ಕೇಳುವ. ಒಂದು ಕಾಲದಲ್ಲಿ ಒಬ್ಬ ಹುಡುಗ ಸ್ವಲ್ಪ ಅಕ್ಕಿ ಮತ್ತು ಒಂದು ಚಮಚ ಹಾಲು ಇಟ್ಕೊಂಡು, "ನನ್ಗೆ ಯಾರಾದರೂ ಇದರಿಂದ ಪಾಯಸ ಮಾಡಿಕೊಡಿ" ಅಂತ ಹೇಳ್ತಾ ಹೋಗ್ತಿದ್ದ. ಬರೀ ಈ ಎರಡು ಪದಾರ್ಥಗಳಿಂದ ಪಾಯಸ ಮಾಡ್ಲಿಕ್ಕಾಗ್ತಿರ್ಲಿಲ್ಲ. ಹಾಗಾಗಿ ಯಾರು ಕೂಡ ಅವನ ಕಡೆಗೆ ಗಮನ ಕೊಡಲಿಲ್ಲ. ಈ ರೀತಿ ಇಡೀ ದಿನ ಕಳೆಯಿತು. ನಂತರ ಸಂಜೆಯ ಹೊತ್ತಿನಲ್ಲಿ ಒಬ್ಬರು ಬಡ ಮುದುಕಿ ಅವನಿಗೆ ಪಾಯಸ ಮಾಡಿಕೊಡ್ಲಿಕ್ಕೆ ಒಪ್ಪಿದ್ರು. ಅವರು ಆ ಹುಡುಗ ತಂದಿದ್ದ ಅಕ್ಕಿ ಮತ್ತು ಹಾಲಿಗೆ ತಮ್ಮ ಸಕ್ಕರೆಯನ್ನು ಬೆರೆಸಿ ಅದನ್ನು ಬೇಯಲಿಕ್ಕೆ ಒಲೆಯ ಮೇಲೆ ಇಟ್ರು. ಇದನ್ನು ನೋಡಿ ಆ ಹುಡುಗ, "ನೀವು ಪಾಯಸ ತಯಾರಿಸಿ ಇಡಿ, ನಾನು ಹೊರಗಡೆ ಹೋಗಿ ಬರ್ತೇನೆ. ನಾನು ಈ ಪಾಯಸ ತಿನ್ನುವವರೆಗೆ ನೀವು ಈ ಪಾಯಸವನ್ನು ತಿನ್ಬೇಡಿ" ಅಂತ ಹೇಳಿ ಅಲ್ಲಿಂದ ಹೊರಟು ಹೋದ. ಆ ಬಡ ಮುದುಕಿ ಪಾಯಸ ಬೇಯುವವರೆಗೆ ನಿದ್ದೆ ಮಾಡಲಿಕ್ಕೆ ಹೋದ್ರು. ಸ್ವಲ್ಪ ಹೊತ್ತಿನ ನಂತರ ಆ ಪಾಯಸದಿಂದ ಪರಿಮಳ ಬರಲಿಕ್ಕೆ ಶುರುವಾಯಿತು. ಆ ಬಡ ಮುದುಕಿಗೆ ಆ ಪರಿಮಳದಿಂದ ನಿದ್ದೆಯಿಂದ ಎಚ್ಚರಿಕೆಯಾಯಿತು. ಅವರು ಆ ಪಾಯಸ ನೋಡಿದಾಗ ಅವರಿಗೆ ನಂಬಲಿಕ್ಕೆ ಆಗಲಿಲ್ಲ. ಪಾತ್ರೆಯ ತುಂಬ ಪಾಯಸವಿತ್ತು. ಬಡ ಮುದುಕಿಗೆ ಈ ಪವಾಡ ಗಣೇಶ ದೇವರೇ ಮಾಡಿರುವುದು ಅಂತ ಗೊತ್ತಾಯಿತು ಮತ್ತು ಅವರು ಗಣೇಶ ದೇವರಿಗೆ ಕೃತಜ್ಞತೆಯನ್ನು ಸಲ್ಲಿಸಿದ್ರು. ಸ್ವಲ್ಪ ಸಮಯದ ನಂತರ ಆ ಬಡ ಮುದುಕಿಗೆ ಪಾಯಸ ತಿನ್ನುವ ಆಸೆಯಾಯಿತು. ಆದರೆ ಆ ಹುಡುಗ ತಾನು ಬರದೆ ಪಾಯಸ ತಿನ್ನಬಾರ್ದು ಅಂತ ಬಡ ಮುದುಕಿಗೆ ಹೇಳಿದ್ರಿಂದ ಅವರು ಆ ಪಾಯಸವನ್ನು ತಿನ್ಲಿಕ್ಕೆ ಹೋಗ್ಲಿಲ್ಲ. ಹೀಗೆ ಕಾಯ್ತಾ ತುಂಬಾ ಸಮಯ ಆಯಿತು. ತುಂಬಾ ಸಮಯದ ನಂತರವೂ ಆ ಹುಡುಗ ಬರದೇ ಇದ್ದಾಗ ಬಡ ಮುದುಕಿಗೆ ಹಸಿವು ತಡ್ಕೊಳ್ಳಿಕ್ಕಾಗ್ಲಿಲ್ಲ. ಹಾಗಾಗಿ ಅವರು ಸ್ವಲ್ಪ ಪಾಯಸವನ್ನು ಗಣೇಶ ದೇವರಿಗೆ ಅರ್ಪಿಸಿ ತಾವು ಕೂಡ ಪಾಯಸವನ್ನು ಪೂರ್ತಿಯಾಗಿ ತಿಂದ್ರು. ಬಡ ಮುದುಕಿ ಪಾಯಸ ತಿಂದ ನಂತರ ಆ ಹುಡುಗ ಬಂದು ಪಾಯಸ ಕೇಳಿದ. ಆಗ ಬಡ ಮುದುಕಿ ಆ ಹುಡುಗನಲ್ಲಿ ಕ್ಷಮೆ ಯಾಚಿಸಿದ್ರು. ಅದಕ್ಕೆ ಆ ಹುಡುಗ, "ಪರವಾಗಿಲ್ಲ, ನೀನು ಮೊದಲು ಪಾಯಸವನ್ನು ನನಗೆ ಅರ್ಪಿಸಿ ನಂತರ ತಿಂದಿರುವುದು" ಎಂದು ಹೇಳಿದ. ಆಗ ಆ ಬಡ ಮುದುಕಿಗೆ ತಾನು ಸಹಾಯ ಮಾಡಿದ್ದು ಗಣೇಶ ದೇವರಿಗೆ ಎಂದು ತಿಳಿಯಿತು ಮತ್ತು ಅವರು ಗಣೇಶ ದೇವರ ಕಾಲಿಗೆ ಬಿದ್ರು. ಆಗ ಗಣೇಶ ದೇವರು ಆ ಬಡ ಮುದುಕಿಗೆ ವರ ಕೇಳಲಿಕ್ಕೆ ಹೇಳಿದ್ರು. ಆಗ ಆ ಬಡ ಮುದುಕಿ ಯೌವನ ಮತ್ತು ಐಶ್ವರ್ಯವನ್ನು ಕೇಳಿದ್ರು. ಈ ಕಥೆಯಿಂದ ನಾವೇನು ತಿಳ್ಕೊಳ್ಬೇಕಂದ್ರೆ, ಯಾರಾದರೂ ಸಹಾಯ ಕೇಳಿದ್ರೆ ನಾವು ಅವರಿಗೆ ಸಹಾಯ ಮಾಡಬೇಕು ಅಂತ. ದೇವರು ಯಾವ ವೇಷದಲ್ಲಿ ನಮ್ಮ ಬಳಿ ಬರ್ತಾರೆ ಅಂತ ಹೇಳಲಿಕ್ಕಾಗುದಿಲ್ಲ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಇದರಲ್ಲಿ ಯಾವುದು ರಾಮವಲ್ಲಭ ತಾಯಿಯ ಹೆಸರಲ್ಲ ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ ಸುನಯನ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಲಲಿತಾ ಟಿಎಂ. ಲಲಿತಾ ಅವರೇ, ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಶ್ರಾವಣ ಮಾಸದಲ್ಲಿ ಇನ್ನು ಎಷ್ಟು ಬುಧವಾರ ಉಳಿದಿದೆ? ಎ 1, ಬಿ 2, ಸಿ 3, ಡಿ 4. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸರ್ವಸಿದ್ಧಿಕರ ಗಣೇಶ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಗಣೇಶಾಯ ನಮಃ" ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावर्तनं भक्त्या पठेन्नित्यं तु यो नरः। ॐ गणेशाय नमः।